श्रीगुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं 32 मत्स्यावतारवर्णनम्। पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यत् अकाण्डकल्पे निद्रोन्मुखब्रह्ममुखात् हृतेषु वेदेषु अधित्सः किल मत्स्यरूपम्। सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिः त्वम् अदृश्यथाः कश्चन बालमीनः। क्षिप्तं जले त्वां चकितं विलोक्य निन्ये अम्बुपात्रेण मुनिस्वगेहम्। स्वल्पैः अहोभिः कलशीञ्च कूपं वापीन् सरश्च आनशिषे विभो त्वम्। योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं। पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन् अयासीः। प्राप्ते त्वदुक्ते हनि वारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धम् अपारवारिणि उद्घूर्णमानः शरणं ययौ त्वाम्। धरां त्वदादेशकरीम् अवाप्तां नौरूपिणीम् आरुरुहुस्तदा ते। तत्कम्पकम्प्रेषु च तेषु भूयः त्वम् अम्बुधेः आविरभूर्महीयान्। झषाकृतिं योजनलक्षदीर्घां दधानम् उच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्टा मुनयः त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः। आकृष्टनौकः मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं च उपदिशन् अचारीः। कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तम् वैवस्वताख्यं मनुम् आदधानः क्रोधात् हयग्रीवम् अभिद्रुतो भूः। स्वतुङ्गशृङ्गक्षतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु।